ॐ येनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं येन यज्ञस्त्रायते सप्तहोता तन्मे मनःशिव सङ्कल्पमस्तु येन कर्माणि प्रचरन्ति धीरा यतो वाचा मनसा चारुयन्ति यः संमितमनुसयन्ति प्राणिनस्तन्मे मनःशिव सङ्कल्पमस्तु येन कर्माण्यपशो मनीषिणो यज्ञे कृण्वन्ति विदथेषु धीराः यदपूर्वै यक्षमन्तः प्रजानां तन्मे मनःशिव सङ्कल्पमस्तु यत्प्रज्ञानमुत चेतोदयश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरुते किञ्चन कर्म क्रियते तन्मे मनःशिव सङ्कल्पमस्तु सुषारधिरस्वानि वयन्मनुष्यान्ने नीयते सुबिर्वाजिन इव हृत्प्रतिष्ठन् यदजिरञ्जिविष्टं तन्मे मनःशिव सङ्कल्पमस्तु यस्मिन् ऋचः सामयजोगुंसि यस्मिन् प्रतिष्ठारदनाभाविवाराः यस्मिग्श्चित्तगुं सर्वमोतं प्रजानां तन्मे मनःशिव सङ्कल्पमस्तु यदत्र षष्ठं त्रिशतगुं सुवीरै यज्ञस्य गुह्यन्नवनावमाय्यं दश पञ्चत्रिगुंशतै यत्परञ्च तन्मे मनःशिव सङ्कल्पमस्तु यज्जाग्रतो दूरमुदैति दैवं तदु सुप्तस्य तदैवैति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनःशिव सङ्कल्पमस्तु येनेदं विश्वं जगतो बभूव ये देवापि महतो जातवेदाः तदेवाग्निस्तमसो ज्योतिरेकं तन्मे मनःशिव सङ्कल्पमस्तु येन द्यौ पृथिवी चान्तरिक्षं च ये पर्वता प्रदिशो दिशश्च येनेदं जगद्व्याप्तं प्रजानां तन्मे मनःशिव सङ्कल्पमस्तु ये मनोहृदये च देवा ये दिव्या आपो ये सूर्यरश्मिः ते श्रोत्रे चक्षुषी सञ्चरन्तं तन्मे मनःशिव सङ्कल्पमस्तु अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यत् सूक्ष्मतरं ज्ञेयं तन्मे मनःशिव सङ्कल्पमस्तु एका च दशशतं च सहस्रं चायुतं च नियुतं च प्रयुतं चाद्भुतं च यद्भुतं च तन्मे मनःशिव सङ्कल्पमस्तु ये पञ्चादशशतगुं सहस्रमयुतं यद्भुतं च ते अग्निचित्तेष्टकास्तगुं शरीरं तन्मे मनःशिव सङ्कल्पमस्तु वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् यस्य योनिं परिपश्यन्ति धीरास्तन्मे मनःशिव सङ्कल्पमस्तु यस्त्यैतं धीरा पुनन्ति गवयो ब्रह्माणमेतं त्वां वृणुतमिन्दुं स्थावरं जङ्गमं द्यौराकाशं तन्मे मनःशिव सङ्कल्पमस्तु परात् परतरं चैव यत्पराश्चैव यत्परात् परतो ज्ञेयं तन्मे मनःशिव सङ्कल्पमस्तु परात् परतरो ब्रह्मा तत्परात् परतो हरिः तत्परात् परतो दीचस्तन्मे मनःशिव सङ्कल्पमस्तु या वेदाधिषु गायत्री सर्वव्यापी महेश्वरी ऋग्यजुस्सामाथर्वैश्च तन्मे मनःशिव सङ्कल्पमस्तु यो वै देवं महादेवं प्रयतः प्रणवः शुचिः यः सर्वे सर्ववेदैश्च तन्मे मनःशिव सङ्कल्पमस्तु
प्रयतप्रणवोङ्कारं प्रणवं पुरुषोत्तमम् ओङ्कारं प्रणवात्मानं तन्मे मनःशिवसङ्कल्पमस्तु योऽसौ सर्वेषु वेदेषु पठ्यते ह्यज ईश्वरः अकायो निर्गुणो ह्यात्मा तन्मे मनःशिवसङ्कल्पमस्तु गोभिर्जुष्टं धनेन ह्यायुषा च बलेन च प्रजया पशुभिः पुष्कराक्षं तन्मे मनःशिवसङ्कल्पमस्तु त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृता तन्मे मनःशिवसङ्कल्पमस्तु कैलासशिखरे रम्ये शङ्करस्य शिवालये देवतास्तत्र मोदन्ते तन्मे मनःशिवसङ्कल्पमस्तु कैलासशिखरावासं हिमवद्गिरिकन्यका नीलकण्ठं त्रिनेत्रं च तन्मे मनःशिवसङ्कल्पमस्तु विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्तमुत विश्वतस्पातु सम्बाहुभ्यान्नमतिसम्पतत्रयद्या वा पृथिवी जनयन् देव एकस्तन्मे मनःशिवसङ्कल्पमस्तु चतुरो वेदानधीयीत सर्वशास्त्रमयं विदुः इतिहासपुराणान् तन्मे मनःशिवसङ्कल्पमस्तु मानस्तोके तनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधेर्हविष्मन्तो नमसा विधेमते तन्मे मनःशिवसङ्कल्पमस्तु मानो महान्तमुत मानो अर्भकं मानवुक्षन्तमुत मानवुक्षितम् मानो वधे पितरं मोतमातरं प्रियामानस्तनुवो रुद्ररीरिषस्तन्मे मनःशिवसङ्कल्पमस्तु ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमस्तन्मे मनःशिवसङ्कल्पमस्तु कद्रुद्राय प्रचेतसे मीडुष्टमायतव्यसे वोचेमचन्तमगुं हृदे सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु तन्मे मनःशिवसङ्कल्पमस्तु ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमसः सुरुसो वेन आवह सबुध्निया उपमा अस्य विष्टाः सतश्च योनिमसतश्च विवस्तन्मे मनःशिवसङ्कल्पमस्तु यः प्राणतो निमिषतो महित्वैकयद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम तन्मे मनःशिवसङ्कल्पमस्तु या आत्मदा बलदा यस्य विश्व उपासते प्रशिशय्यस्य देवाः यस्य छायामृतै यस्य मृत्युः कस्मै देवाय हविषा विधेम तन्मे मनःशिवसङ्कल्पमस्तु यो रुद्रो अग्नौ यो अप्सु यवोषधीषु यो रुद्रो विश्वा भुवना विवेच तस्मै रुद्राय नमो अस्तु तन्मे मनःशिवसङ्कल्पमस्तु गन्धद्वारान्धुराधर्षा नित्यपुष्टाङ्करीषिणीम् ईश्वरीघुं सर्वभूतानां तामिओपह्वये श्रियं तन्मे मनःशिवसङ्कल्पमस्तु नमकं चमकं चैव पुरुषसूक्तं च यद्विदुः महादेवं च तत्तुल्यं तन्मे मनःशिवसङ्कल्पमस्तु य इदगुं शिवसङ्कल्पगुं सदा ध्यायन्ति ब्राह्मणाः ते परं मोक्षं गमिष्यन्ति तन्मे मनःशिवसङ्कल्पमस्तु ॐ नमो भगवते रुद्राय इति शिवसङ्कल्पः।